त्रैदेन यज्ञेन यजन्ते एष वै प्रभुर्नाम यज्ञः सर्वगो हवै तत्र प्रभु भवति यत्रैतेन यज्ञेन यजन्ते एष वा ऊर्जस्वान्नाम यज्ञः सर्वगो हवै तत्रार्जस्वद्भवति यत्रैतेन यज्ञेन यजन्ते एष वै पयस्वान्नाम यज्ञः सर्वगो हवै तत्र पयस्वद्भवति यत्रैतेन यज्ञेन यजन्ते एष वै विधृतो नाम यज्ञः सर्वगो हवै तत्र विधृतं भवति यत्रैतेन यज्ञेन यजन्ते एष वै व्यावृत्तो नाम यज्ञः सर्वगो हवै तत्र व्यावृत्तं भवति यत्रैतेन यज्ञेन यजन्ते एष वै प्रतिष्ठितो नाम यज्ञः सर्वगो हवै तत्र प्रतिष्ठितं भवति यत्रैतेन यज्ञेन यजन्ते एष वै तेजस्वी नाम यज्ञः सर्वगो हवै तत्र तेजस्वी भवति यत्रैतेन यज्ञेन यजन्ते एष वै ब्रह्मवर्चसी नाम यज्ञः आह वै तत्र ब्राह्मणो ब्रह्मवर्चसी जायते यत्रैतेन यज्ञेन यजन्ते एष वातिव्याधी नाम यज्ञः आह वै तत्र राजण्योऽतिव्याधी जायते यत्रैतेन यज्ञेन यजन्ते एष वै दीर्घो नाम यज्ञः दीर्घायुषो ह वै तत्र मनुष्या भवन्ति यत्रैतेन यज्ञेन यजन्ते एष वै क्लुप्तो नाम यज्ञः कल्पते ह वै तत्र प्रजाभ्यो योगक्षेमः यत्रैतेन यज्ञेन यजन्ते शतमानं भवति शतायुः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति हरिः ॐ ఒక
Now